ओं दधिग्रामणो आगारिघं विष्णो रसवस्य पारिणः सुरभिनो मुखाद्गरद्व्रणायुगुं घेदारिघता श्रीभगवते गौरीकेदारेश्वराय नमः। दधिस्नानं समर्पयामि दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते शुद्धात्मनीयं जलं समर्पयामि। ओं घृतं मिमिक्षे घृतमस्य जोर्घृते श्रितो घृतम् अवस्य धाम अनुघधमावः मादयसस्वा घृतं मृगभवक्षिव्यं मधुपाधारिधायते मधुक्षरन्ति सिन्धवः माधीर्णः सन्धो घधी मधुनक्तमुदो घसो मधुमत्वाधिभगो रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमामस्तु सूर्यः माभिर्गावो भवन्तु नः अपागुरसमुद्भयसगो सूर्ये सन्तगो समाहितम् अपागुरसस्यजोरसस्तम्भो गृह्णाम्युत्तममुपयामगृहीतोऽसीन्द्राय त्वारुष्टं गृह्णाम्येघते योनिरिन्द्राय त्वाजुष्ट